अथ श्री दुर्गा सप्तसती द्वितीयो अध्यायः विनियोगः। ओम मध्यम चरित्रस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उषिक्षन्दः शाकंभरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदः स्वरूपं श्री महालक्ष्मी प्रीत्यर्थं मध्यम चरित्र जपे विनियोगः। ध्यानम् ओम अक्षत्रक परशुंगदेशु कुलिशं पद्मं धनुषकुंडिकां दंडं शक्तिमसिं च चर्मजलजं घंटां सुराभाजनं तूलं पाशसुदर्शने च दधतीं हस्तैः प्रसन्नाननां सेवे सैरिभमर्दनीमिह महालक्ष्मीं सरोज स्थितां। ॐ ह्रीं ऋषिरुवाचो देवासुरमभूद्युद्धं पूर्णमब्दशतं पुरा महिखेसुराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवान् इन्द्रो महिषासुरः। ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेश गरुड़ध्वजौ यथावृत्तं तयोस्तद्वन् महिषासुरचेष्टितं श्रीदशा कथयामासुर देवाभिभव विस्तरं सूर्येन्द्राग्न्यनिलेन्दूनां यमस्य वरुणस्य च अन्येखां चाधिकारान् स स्वयमेवाधितिष्ठति विचरन्ति यथा मर्त्या महिषेण दुरात्मना। एतद्वः कथितं सर्वं मम रारिभिचेष्टितं शरणं वा प्रपन्नाः यस्मो वधस्तस्य विचिन्त्यताम्। इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं सम्भोश्च भ्रिकुटे कुटिलाननौ ततोऽतिकोपपूर्णश्च चक्रिणो वदनात्ततः निश्चक्राम महत्तेजो ब्रह्मणः शङ्करस्य च अन्यैकां चैव देवानां शक्रादीनां शरीरतः निर्गतं समुहत्तेजस् तच्चैक्यं समगच्छत अतीव तेजसकूटं ज्वलन्तं युवपर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेवशरीरजम् एकस्तं तद्भून्नारी व्याप्तलोकत्रयं तिखा यदभुच्छाम्भवं तेजस्तेन जायत तन्मुखं याम्येन्य च भवन् केशा बाहो विष्णुतेजसा। सौम्येन स्तनयोर्युग्मं मध्यं चैन्द्रेण चाभवतो वारुणेन च जङ्घोरो नितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां च कराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्रजापत्येन तेजसा नयनत्रेतयं जज्ञे तथा पावकतेजसा भ्रुवौ च सन्धयोस्तेजः श्रवणावनिलश्च च अन्येखां चैव देवानां संभवस्तेजसां शिवा ततः समस्तदेवानां तेजोराशिसमुद्भवां तां विलोक्यमुदं प्रापुरमरा महिषार्दिताः। शूलं शूलाद्विनिष्कृष्य ददौ तस्यै पिनाकधृक् चक्रं च दत्तवान् कृष्ण समुत्पाद्य स्वचक्रतः शङ्खं च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवान् शापं बाणपूणे तथे कुदे वज्रमिन्द्रः समुत्पाद्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षौ घण्टामैरावतान्वयात् कालदण्डाद्यमोदण्डं पाशं चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालां ददौ ब्रह्माकमण्डलम् समस्तरोमकूपेषु निजरश्मेन दिवाकरः कालश्च दत्तवान् खड्गं त
तस्याश्चर्म च निर्मलम् क्षीरोदश्चामलम् हारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुकु नूपुरौ विमलौ तद्वद् ग्रैवेकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यं च दंशनम् अम्लान् पङ्कजां मालां शिरस्यूरसि चापराम् अददज्जलधिस्तस्यै पङ्कजं चाति शोभनम् हिमवानवाहनं सिंहं रत्नानि विविधानि च ददावशून्यं सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितं नागहारं ददौ तस्यै धत्तेयः पृथिवीमिमाम् अन्यैरप्सुरैर्देवी भूषणैरायुधैस्तथा सम्मानिता ननादोच्चै साट्टः सम्मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितं नभः अमायतातिमहता प्रतिशब्दो महानुभूत् चुक्षुः सकला लोकाः समुद्राश्च च कम्पिरे चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा तामूचुः सिंहवाहिनीं तुष्टूर्मुनयश्चैनां भक्ति नम्रातमूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्ये मम रारयः सन्नद्धाखिलसैन्यास्ते समुत्तस्थुरुदायुधाः आ किमेतदिति क्रोधाभास्य महिषासुरः अभ्यधावत तं शब्दमशेषैरसुरैर्वृतः स ददर्श ततो देवीं व्याप्तलोकत्रयां त्रिषा पादाक्रान्त्या नतभुवं किरीटोल्लिखिताम्बरां शोभिताशेषपातालां धनुर्जानिः स्वनेन तां दिशो भुजसहस्रेण समन्तादवाप्य संस्थितां तथा प्रवृत्ते युद्धं तया देव्यासुरद्विखां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरं महिषासुरसेनानी चिक्षुराख्यो महासुरः युयुधे चामरश्चन्यैश्चतुरङ्गबलान्वितः रथानां युतैखड्भिरुदाग्राख्यो महासुरः अयोध्यतायुतानां च सहस्रेण महाहनुः पञ्चाशद्भिश्च न्यूतैरशिलोमा महासुरः अयुतानां शतैखड्भिर्वाष्कलो युधैरणे गजवादिसहस्रौघैरनेकैः परिवारितः वृत्तो रथानां कोट्या च युद्धे तस्मिन्न युध्यत विडालाख्यो युतानां च पञ्चाशद्भिस्तथा युतैः युधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतसो रथानागहैर्मृताः युधो संयुगे देव्या सह तत्र महासुराः कोटिकोटसहस्रैस्तु रथानां दन्तिनां तथा हयानां च वृतो युद्धे तत्राभून् महिषासुरः तोमरैर्भिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युधो संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षिपुः शक्तिः केचित् पाशांस्तथा परे देवीं खड्गप्रहारैस्तु ते तां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राणि अस्त्राणि चण्डिका लील एव प्रतिच्छेद निजशस्त्रास्त्रवर्षिणी अनयास्तानना देवी अस्तूयमानासुरर्षिभिः मूचासुरदेहेषु शस्त्राणि अस्त्राणि चेश्वरी सोऽपि क्रुद्धो धुतसटो देव्या वाहनकेसरी चचारासुरसैन्येषु वने स्विहुतासनः
निश्वासानुमुचेयांश युध्यमाना रणेम्बिका तयैव सद्यः सम्भूता गणा शतसहस्रशः युधुस्ते परशुभिर्भिन्दिपालाशिपट्टिशैः नाशयन्तो सुरगणान् देवी शक्त्युपबृंहिताः अवादयन्तपटहान् गणाः शङ्खास्तथा परे मृदङ्गाश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिवे खड्गादिभिश्च शतशो निजघान महासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोथिता निपातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरं मुसलेन भृशं हताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तरा सरौघेणौ कृता केचिद्रणाञ्जिरे सेनानुकारिणः प्राणान् मुमुचुस्त्री दशार्दनाः केखाञ्चिद् बाहवश्चिन्ना छिन्नग्रीवास्तथा परे शिरांसे पेतुरन्नेखां मन्ये मध्ये विदारिताः विच्छिन्नजङ्घास्त्वपरे पेतुरुरुभ्यां महासुराः एकबाहवश्चिक्चरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः कबन्धायुधुर्देव्या गृहीतपरमायुधाः नन्दितुश्चापरे तत्र युद्धे तुरिलयाश्रिताः कबन्धाश्चिन्नशिरसः खड्गशक्तिरिष्टे पाणयः तिष्ठतिष्ठेति भासन्तो देवी मन्ये महासुराः पातितै रथनागास्वैर्सुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्राभूत्स महारणः शोणितौघा महानद्यः सद्यस्तत्र पशुस्तृभुः मध्ये चासुरसैन्यस्य वारणासुरवादिनां छडेन तन्महासैन्यम् असुराणां तथाम्बिका निन्नेक्षयं यथा वह्निस्तृणदारु महाक्षयम् स च सिंहो महानादम् उत्सृजन्धुतकेसरः शरीरेभ्यो मरारीणां सूनु विचिन्वति देव्या गणेश तैस्तत्र कृतं युद्धं महासुरैः यथैखां तुतुकुर्देवाः पुष्पवृष्टिमुचो दिवे ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः।